काव्या। ओम श्री गुरुभ्यो नमः। ओम श्री गुरुभ्यो नमः। ओम श्री कृष्णाय परमात्मने नमः। ओम श्री कृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः। अथ तृतीयोऽध्यायः। कर्मयोगः। कर्मयोगः। देवान् देवान् भावयतानेन भावयतानेन देवान् भावयतानेन देवान् भावयतानेन 3 times. देवान् भावयतानेन देवान् भावयतानेन ते देवा ते देवा भावयन्तु वः। भावयन्तु वः। ते देवा ते देवा भावयन्तु वः। भावयन्तु वः। ते देवा भावयन्तु वः। ते देवा भावयन्तु वः। ते देवा भावयन्तु वः। ते देवा भावयन्तु वः। देवान् भावयतानेन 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 ते देवा भावयन्तु वः। परस्परं परस्परं भावयन्तः भावयन्तः परस्परं भावयन्तः परस्परं भावयन्तः परस्परं भावयन्तः परस्परं भावयन्तः श्रेयः श्रेयः परमवाप्स्यथ परमवाप्स्यत वाप्स्यथ परमवाप्स्यथ परमवाप्स्यथ श्रेयः परमवाप्स्यथ श्रेयः परमवाप्स्यथ श्रेयः परमवाप्स्यथ श्रेयः परमवाप्स्यथ श्रेयः परमवाप्स्यथ परस्परं भावयन्तः श्रेयः परमवाप्स्यथ परस्परं भावयन्तः श्रेयः परमवाप्स्यथ परस्परं भावयन्तः श्रेयः परमवाप्स्यथ परस्परं भावयन्तः श्रेयः परमवाप्स्यथ One more time. परस्परं भावयन्तः श्रेयः परमवाप्स्यथ देवान् भावयतानेन ते देवा भावयन्तु वः। परस्परं भावयन्तः श्रेयः परमवाप्स्यथ देवान् भावयतानेन ते देवा भावयन्तु वः। परस्परं भावयन्तः श्रेयः परमवाप्स्यथ देवान् भावयतानेन ते देवा भावयन्तु वः। परस्परं भावयन्तः श्रेयः परमवाप्स्यथ देवान् भावयतानेन ते देवा भावयन्तु वः। परस्परं
भावयन्तः श्रेयः परमवाप्स्यथ। One more time. देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। One more time. देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। Very good. Okay. Hari Om.